भविष्यति। एतस्य पुस्तकस्य लेखकः श्री वेङ्कटेश महाभागः अत्रैव मञ्चे विराजमानाः सन्ति। वेङ्कटेश महोदयः इन्दिरानगर निवासिनः, सरलाः, सज्जनाः तथैव कार्यसाधकाः सन्ति। एतेषां लिखितानि त्रीणि पुस्तकानि अपि अस्माकं विभागे एव प्रकटितानि। संस्कृतव्यवहारकोशस्य प्रथमभागः, द्वितीयभागः तथैव तृतीयभागः। इदानीं चतुर्थभागस्यापि प्रकटनम् इदानीम् अत्रैव भविष्यति। ज्येष्ठाः वदन्ति उत्साहिनां नास्त्यसाध्यं नराणां मार्गारब्धाः सर्वयत्नाः फलन्ति इति। एतस्य वाक्यस्य साक्षिरूपेण सन्ति एते महाभागाः, प्रमाणरूपेण सन्ति एते महाभागाः। महता परिश्रमेण असाध्यं साधितवन्तः एते महाभागाः। इदानीं बहु महता प्रयत्नेन एतत् कार्यं साधितवन्तः सन्ति अस्माकं वेङ्कटेश महाभागाः। एतस्मिन् पुस्तके किमस्ति एतस्मिन् विषये 4 वाक्यानि वदति संस्कृतविदुषी रम्या। हरि ओं नमस्सभाये। श्रीयुत वेङ्कटेश महोदयस्य व्यवहारकोशः पुस्तकस्य चतुर्थभागः पुस्तकस्य लोकार्पणं भवति। इदानीं जीवनस्य प्रतिनित्यव्यवहारेषु संस्कृतभाषां सरलतया व्यवहर्तुं महोदयस्य पूर्वतन 3 पुस्तकानि एव निदर्शनमस्ति। किन्तु एषः चतुर्थः पुस्तकः, अतः वदन्ती अस्मि 3 पुस्तकानि एव निदर्शनानि सन्ति। अस्मिन् पुस्तके अपि अन्यान्यक्षेत्रे संस्कृतं व्यवहर्तुं शक्यते, कथं व्यवहर्तुं शक्यते इति सूचितमस्ति। सामान्यपुस्तकेषु शब्दाः न लभते, तादृशशब्दाः अत्र सन्ति। सर्वेषु संस्कृतगृहेषु, शालासु, महाविद्यालयेषु, ग्रन्थालयेषु एतादृशपुस्तकानि आवश्यकं स्थापनीयम् इति मम निवेदनं। महोदयस्य परिश्रमार्थं बहु अभिनन्दनानि। धन्यवादः महोदय। धन्यवादः भगिनी। इदानीम् उद्घाटनकार्यक्रमः भवति। तत्पूर्वं श्रीपवनः वेणुवादनं करोति। अस्माकम् उद्घाटनस्य मङ्गलरूपेण आरम्भमङ्गलरूपेण।
धन्यवादः। इदानीं वेङ्कटेश